त्वदन्य पाणिभ्याम्। त्वदन्य पाणिभ्याम्। त्वदन्य पाणिभ्याम्। अभय वरदो दैवत गणः। अभय वरदो दैवत गणः। अभय वरदो दैवत गणः। त्वमेका नैवासी। त्वमेका नैवासी। त्वमेका नैवासी। प्रकटित वराभीत्यभिनया। प्रकटित वराभीत्यभिनया। प्रकटित वराभीत्यभिनया। भयात्रातुं दातुं। भयात्रातुं दातुं। भयात्रातुं दातुं। फलमपि च वाञ्छा समधिकम्। फलमपि च वाञ्छा समधिकम्। फलमपि च वाञ्छा समधिकम्। शरण्ये लोकानां। शरण्ये लोकानां। शरण्ये लोकानां। तव हि चरणावेव निपुणौ। तव हि चरणावेव निपुणौ। तव हि चरणावेव निपुणौ। ఇప్పుడు మనము నాలుగో శ్లోకం లైన్ బై లైన్ చెప్పేసుకుందామా? సరే. త్వదన్య పాణిభ్యాం అభయ వరదో దైవత గణః। త్వదన్య పాణిభ్యాం అభయ వరదో దైవత గణః। త్వదన్య पाणिभ्याम् अभय वरदो दैवत गणः। त्वमेका नैवासी प्रकटित वराभीत्यभिनया। त्वमेका नैवासी प्रकटित वराभीत्यभिनया। त्वमेका नैवासी प्रकटित वराभीत्यभिनया। भयात्रातुं दातुं फलमपि च वाञ्छा समधिकम्। भयात्रातुं दातुं फलमपि च वाञ्छा समधिकम्। भयात्रातुं दातुं फलमपि च वाञ्छा समधिकम्। शरण्ये लोकानां तव हि चरणावेव निपुणौ। शरण्ये लोकानां तव हि चरणावेव निपुणौ। शरण्ये लोकानां तव हि चरणावेव निपुणौ। రెండు రెండు లైన్లు చెప్పుకుందాం. సరే. త్వదన్య పాణిభ్యాం అభయ వరదో దైవత గణః। త్వమేకా నైవాసీ ప్రకటిత వరాభీత్యభినయా।
अरण्यः पाणिभ्याम् अभयवरदो दैवतगणः त्वमेकानैवासि प्रकटितवराभीत्यभिनया त्वदन्यः पाणिभ्याम् अभयवरदो दैवतगणः त्वमेकानैवासि प्रकटितवराभीत्यभिनया भयात्रातुं दातुं फलमपि च वाञ्छासमधिकम् शरण्ये लोकानां तव हि चरणावेव निपुनो भयात्रातुं दातुं फलमपि च वाञ्छासमधिकम् शरण्ये लोकानां तव हि चरणावेव निपुनौ भयात्रातुं दातुं फलमपि च वाञ्छासमधिकम् शरण्ये लोकानां तव हि चरणावेव निपुनौ सबाश ఇప్పుడు మొత్తం శ్లోకం నేను చెప్తాను, ఒకసారి నువ్వు చెప్పు, తర్వాత మన ఇద్దరం కలిసి పాడదాం. అధన్య పాణిభ్యాం అభయవరదో దైవతగణః త్వమేకానైవాసి ప్రకటితవరాభీత్యభినయా भयात्रातुं दातुं फलमपि च वाञ्छासमधिकम् शरण्ये लोकानां तव हि चरणावेव निपुनौ त्वदन्यः पाणिभ्याम् अभयवरदो दैवतगणः त्वमेकानैवासि प्रकटितवराभीत्यभिनया भयात्रातुं दातुं फलमपि च वाञ्छासमधिकम् शरण्ये लोकानां तव हि चरणावेव निपुनो सबाश कलिसि पाडदम इप्पुडु मनं त्वधन्यः पाणिभ्याम् अभयवरदो दैवतगणः त्वमेकानैवासि प्रकटितवराभीत्यभिनया भयात्रातुं दातुं फलमपि च वाञ्छासमधिकम् शरण्ये लोकानां तव हि चरणावेव निपुनौ